ॐ श्रीं ह्रीं क्लीं क्लौं गणपतये नमः परभरदसर्वजनं नैवशमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्येन ॐ नमः शिवाय ॐ ॐ ॐ ॐ ौरचर वेणुगोपाले स्वामी नौ ओं झां ओम राउ नम ओम नम शिवाय वेणुदत्तायेय नम ओं ऐं द्रौ गृं श्री वेणुदत्तलम ओं ह्रीं राीं राष्णुशक्त नम कमलाचक्रवा नम ओं पूर्ण स्वर्णकुंभकल ओम श्री महोलिता श्री सरस्वती जे जे नम मुख भावनास्त्रोत्र धात्री पवित्र जगदव जगदवन जत्री वेदव ने विभवनवरदां तां मृजदां वाक्यदेवें सुमनसहृदिगम्यां भारते भावयामि ऋतजनमुखसन्तोषस्याधात्रीं पवित्रां जगदवनजनित्रीं वेदवनेदां त्वाम् विभवनवरदां तां मृदिं वाक्यदेवीं सुमनसौहृदिगम्यां भारतीं भावयामि विधिहरिहर वन्द्यां वेदनादस्वरूपां ग्रहरस सा, ग्रहरसरवशास्त्रज्ञाप शास्त्रज्ञापयेत्रीं सुनेत्राम् अमृतमुखसमन्तां व्याप्तलोकां विधात्रीं सुमनसहृदिगम्यां भारके भावयामि सुतकनकविभूषां नृत्यगानप्रियां ताम् शतगुणहिमरस्मीरम्यमुख्याङ्गशोभां सकलदुरितनाशां विश्वभावं विभावाम्, सुमनसौहृदि गम्यां भारतीं भावयामि समरुचिफलदानां सिद्धिदात्रीं सुरेद्यां शमदमगुणयुक्तां शान्तिदां शान्तरूपाम् अगणितगुणरूपां ज्ञानवेद्याम्बुधाद्यां सुमनसवृदिगम्यां भारतीं भावयामि विकटविदितरूपां मुख्यभूता मणिमुकुट विभूषा मुक्ति प्रदा मुनिपदप सिद्धदेशमन सवृजिग्या भावयामी श्रीभारती भावनास्त्रोहूर्द श्री भारती देवतायै नमः श्रीभवसोदर्य श्री भवसोदर्यष्टकम् श्री भजतां कल्पलतिका भवभीतिविभञ्जनी भव्याय भ्रमराभकूया भव्यायोदरीपाथोज शरद्र निभा वरदानता भूयावयावदरी कामयापय जनुषारम य

शौन का मुनिस्तुता कनकाभतुर्भूयाय भोदरी वरदापनमे पारदावि नीनदाबक चा भूयायोदरी भिनता गाशीघ्र

कष्टनाशकरं कृतं इष्टदं पठ्रं शीघ्रमष्टसिद्धेर्णवाप्नुयात् इति श्रीसच्चिदानन्दशिवाभिनवनृसिंहपारती स्वामिविरचितं श्रीभवसोदर्यष्टकं सम्पूर्णम् ॐ ी सरस्वती जे जयीरभी सरस्वत्यष्टकम् अमला विश्ववन्द्या सा कमला करमालिनी विमला प्रणिभावो व्या कमलाया सरस्वती वाणसंस्थाङ्गरूपाया स्वर्णरत्नविभूषिता भारती श्वेत वर्णा वो व्या सरस्वती वरदाभय रुद्राचा पुस्तक धारिणी सरसा सा सरोजस्ता सारा वो व्या सरस्वती सुंदरी सुमुखी पद्म मधुरा चा कुंडा भाषा सदा वो व्याद सरस्वती रुद्राचलिपिता कुंभा मुद्रा दुर्तका राम भुजा बद्रादा सरस्वती रक्तकाऊ से या रत्नाज्ञा व्यक्तभू भाषण भूषणा भक्तावृत्पत्म सेक्तावो व्यासरस्वती व्यास्वती चुर्मुख से जाया चुर्वेद स्वूपिणी चुर्भुजा चो व्या चुर्वर्गा सरस्वती हर्वोक प्रपूजायाचंद्र निभानना सर्वजिह्र संस्था सदा वो सरस्वत्यष्टकं नित्यं सकृत् अज्ञैर्विमुच्यते सोऽयं प्राज्ञैरिष्टश्च लभ्यते इति सरस्वत्यष्टकं सम्पूर्णम् ॐ सरस्वत्यै नमः श्रीसरस्वतीनक्षत्रमालास्तवः अयि देवि सरस्वति त्वदीयाः श्रुतिदारः परिलेडुमुद्यतां नः स्वयमेव तव दुहानाम् मातरि मां सनादयेधाः अरुणाधरबिम्बमं भुजाक्षं करुणावर्षिकटाक्षचेलिकरक्षं वदन्त वहन्त भारोल्लङ्घ्य विशृङ्खलचक्रा अकलङ्कशरश्च शङ्का लक्षाप्यः सदृक्षा तव वाणि वक्त्रभङ्ग्या अदरः पुनरम्बपक्वबिम्बे पटली पाटलि त्वा मां पाटलिमापवादवीरः नव वा सेरदंबो जवन अच्छे विच्छतांबा परिजे पर तु मलं परिजे तु परिजे तु मलं भवत पदश्री इतिवादो प्यसद्रुत्सादिचुगंजा सब देवी न केवलं मुखेन्दोर विकलंके शुभिशेषलेखनीया अभिदोष पोतावंग्री पंक्ताजाग्रे कृतो न खेन्दवोऽपि अनिमातमकन्तमध्यभागे महिमानं निरुणद्धि निर्विवादं परिपाटलिमा च पाणिपादा धरबिम्बे तनुकान्तिपाण्डिमानम् अपि मौलिपदे पदं भवत्याः शिशिनाहन्तजडेन शान्तमेन अत एव भवत्पदाब्ज सेवा विरही नित्यनिरूढमौग्ध्यकास्य अविशङ्कितदोषगन्धवार्तां विशदाशेषगुणां विचित्रभूषां रसपोषविशेषिताम् विधातां नयनैस्त्वां श्रवणैर्वयं भजामः जननीं रजनीकरावतंसां जगतां जङ्गमपारिजातवल्लीं करुणापरिणाहि नेत्रयात्रां कतिचित्त्वां हृदये वहन्ति धन्याः पारिमण्डलकन्तिभारनम्रां त्रिजग त्रिजगन्मङ्गल दीर्घ दीपलेशां सुकृतां रसनाञ्चले गलन्तीम् भवतीं चेतसि भावयन्ति धन्याः भवती पमवतीर्यपित्तवीद्यां विहरन्तीं विविधैर्विभूतिभारैः भुवनाद्भुतविभ्रमाभिरामां कुलकैकैरपि पूजयन्ति धन्याः पतता हृदि

यं कृपाते भवतीं भवते व्रवेदनार्ताः परमानन्दपयो दिवीचिमालां वचसा मधिदेवते वयन्ते मनसामं सो धन्यधन्याः जगतामधिपत्निःसपत्नं त्वयि चित्तं मममग्नमस्तु मातः पदयोर्द्वयमद्वयम् पदं वा तव जानन्नपि मामधन्यधन्याः निखिलागमनिर्विवादगिहितं सहजानन्दतरङ्गदन्तुरं ते मनसः कुहरे वयं पदपदन्ते गगनोल्लङ्गि कथं कदं महा वहामः स्वरस पदं यत्

अपरा पुनरात्त चित्र वेशा भुवनं पुष्यति भूमिका विभूति अथवा कदये मतं भवत्या महिमानं अभिमहतोपि भो महत्या अपि वां मनसा ध्वनि ध्वनन्ते कदयेत् कः विनापि यत्त्वया स्यात् चिदचित् ्याचिदचिद्भ्याम् प्रविभागभङ्गि विश्वे तत होमहिमद्भुतं तवेदं परमस्मात् पुनरम्बयासि साः तदलम्बदलङ्गिनि त्वदीये मुखरीभूय मुहुर्विभूतिपूरे अपि वा विनयोक्तिविः कृतन्ते शिशुसंलापवसो हि मातृवर्गः जय देवी गुणत्रयकेशे जय हे देवी गुणत्रयकूषे जय देवी तम प्रवेश दूरे जय हे देवी निज प्रकाश धारे ते स्तुति मौक्तिकुत श्री स्वयंग्रंथत हम तसन्नी तदीय तव देवी कंठभूषा पदवीं प्राप्य कृतार्दतां प्रयातुष्णलीलासुखवाप्सुविक्षं नक्षत्रमालेयमभूतपूर्वा कृष्णस्य देवस्य गिरस्य देव्या कलाञ्चले वर्षतु हर्षदाराः इति कृष्णकेलिसुखवङ्गये मां मतिमान् परिचिनोतु जिह्मया

లోకా సమస్త సుఖినో లో సమస్త భవంతు లోకా సమస్త సుఖినో శాంతి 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 ఈ సరస్వతి స్తోత్రాలను ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది విద్యాభివృద్ధి కలుగుతుంది పదవి ఉన్నతి కలుగుతుంది సర్వకార్య సిద్ధి కలుగుతుంది ఆ సరస్వతి దేవి యొక్క కృపా కటాక్షాలు మీకు ఎల్లప్పుడూ ఉండాలని ఆ సరస్వతీదేవి అనుగ్రహంతో నేను నిమిత్త మాత్రం నై ఆ తల్లి సంకల్పంతో మీకు ఈరోజు వినిపించడమైనది శుభం భూయాత్